माणिक्यवीणाम् उपलालयन्तीं मदालसां मञ्जुलवाग्विलासां माहेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसां स्मरामि। चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागशोणे पुण्ड्रेक्षु पाशाङ्कुशपुष्पबाणहस्ते नमस्ते जगदेकमातः। माता मरकतश्यामा मातङ्गी मदशालिनी कुर्यात् कटाक्षं कल्याणी कदम्बवनवासिनी। जय मातङ्गतनये जय नीलोत्पलद्युते जय सङ्गीतरसिके जय लीला शुकप्रिये। जय जननी सुधा समुद्रान्तहृद्यन्मणिद्वीपसंरूढबिल्वाटवी मध्यकल्पद्रुमाकल्पकादम्बकान्तारवासप्रिये कृत्तिवासप्रिये सर्वलोकप्रिये सादरारब्धसङ्गीतसम्भावना सम्भ्रमालोल नीपस्रगाबद्धचूलीसनातत्रिके सानुमत्पुत्रिके शेखरीभूतशीतांशुरेखामयूखावलि बद्धसुस्निग्धनीलालकश्रेणिशृङ्गारिते लोकसम्भाविते कामलीलाधनुस्सन्निभभ्रूलता पुष्पसन्तोह सन्देह कृल्लोचने वाक्सुधा सेचने चारुगोरोचना पङ्ककेलीललामाभिरामे सुरामे रमे प्रोल्लसत्पालिका मौक्तिका श्रेणिका चन्द्रिका मण्डलोद्भासि लावण्यगण्डस्थलन्यस्तकस्तूरिका पत्ररेखा समुद्भूत सौरभ्य सम्भ्रात भृङ्गाङ्ग सङ्गीत सान्द्रीभवन्मन्द्रतन्त्री स्वरे सुस्वरे भास्वरे वल्लकी वादन प्रक्रियालोलतालीदलाबद्ध ताटङ्कभूषा विशेषान्विते सिद्ध सम्मानिते दिव्यहालामदोद्वेलहेलालसच्चक्षुरान्दोलन श्रीसमाक्षिप्तकर्णैकनीलोत्पले श्यामले पूरिताशेषलोकाभिवाञ्छाफले निर्मले श्रीफले स्वेदबिन्दुलसत्फाललावण्यनिष्यन्द सन्दोह सन्देहकृन्नासिका मौक्तिके सर्वमन्त्रात्मिके कालिके मुग्धमन्दस्मितोद्दारवक्त्रस्फुरत्पूगताम्बूलकर्पूरखण्डोत्करे ज्ञानमुद्राकरे सर्वसम्पत्करे पद्मभास्वत्करे श्रीकरे कुन्दपुष्पद्युतिस्निग्धदन्तावलि निर्मलालोलकल्लोलसम्मेलन स्मेरशोणाधरे चारुवीणाधरे पक्वबिम्बाधरे। सुल। ललित नव यौवनारम्भ चन्द्रोदयोद्वेल लावण्य दुग्धार्णवाविर्भवत्कम्बु बिम्बोक्तभृत्कन्धरे सत्कला मन्दिरे मन्थरे दिव्यरत्नप्रभाबन्धुरच्छन्नहारादिभूषा समुद्योतमानानवद्यांशु शोभे शुभे रत्नकेयूररश्मिच्छटापल्लवप्रोल्लसद्दोर्लताराजिते योगिभिः पूजिते विश्वदिन्मण्डलव्यापि माणिक्य तेजस्फुरत्कङ्कणालङ्कृते विभ्रमालङ्कृते साधुभिः सत्कृते वासरारम्भवेला समुच्छृम्भमाणारविन्दप्रतिद्वन्द्वि पाणिद्वये सन्ततोऽत्यद्वये अद्वये दिव्यरत्नोर्मिकादीदितिस्तोमसन्ध्यायमानाङ्गुलि पल्लवोद्यन्नकेन्दुप्रभामण्डले सन्नताकण्डले चित्प्रभामण्डले प्रोलसत्कुण्डले तारकाराजिनी कोशहारावलि स्मेर चारुस्तना भोगभारानमन् मध्यवल्लीवलिच्छेदवीचि समुल्लास सन्दर्शिताकार सौन्दर्य रत्नाकरे वल्लकी भृत्करे किङ्कर श्रीकरे हेमकुम्भोपमोत्तुङ्गवक्षोजभारावनम्रे त्रिलोकावनम्रे लसद्वृत्तगम्भीरनाभिसरस्तीरशैवालशङ्काकरश्यामरोमावलीभूषणे मञ्जुसम्भाषणे चारुषिञ्जत्कटीसूत्रनिर्भत्सितानङ्गलीलाधनुषिञ्जिनीडम्बरे दिव्यरत्नाम्बरे पद्मरागोल्लसन्मेखलाभास्वरश्रोणिशोभाजितस्वर्णभूभृत्तले चन्द्रिकाशीतले विकसितनव किंशुकाताम्रदिव्यांशुकच्छन्न चारूरुशोभा पराभूतसिन्धूरशोणायमानेन्द्रमातङ्गहस्तार्गले वैभवानर्गले श्यामले कोमलस्निग्धनीलोत्पलोत्पादितानङ्गतूणीरशङ्काकरोदारजङ्घालते चारुलीलागते नम्रदिक्पालसीमन्तिनी कुन्तलस्निग्धनीलप्रभापुञ्जसञ्जात दूर्वाङ्कुराशङ्कसारङ्गसंयोगरिङ्खन्नखेन्दुज्ज्वले प्रोज्ज्वले निर्मले प्रह्वदेवेश लक्ष्मीश भूतेश तोयेश वाणीश कीनाश दैत्येश यक्षेश वागीश कोणेश वाय्वग्निकोटीरमाणिक्यसङ्घष्ट बालातपोद्धामलाक्षारसारुण्य तारुण्य लक्ष्मी गृहीताङ्घ्रिपद्मे सुपद्मे उमे सुरुचिरनवरत्नपीठस्थिते सुस्थिते रत्नपद्मासने रत्नसिंहासने शङ्खपद्मद्वयोपाश्रिते विश्रुते तत्र विघ्नेश दुर्गा वटुक्षेत्रपालैर्युते मत्तमातङ्गकन्यासमूहान्विते मञ्जुला मेनकाद्यङ्गनामानिते भैरवैरष्टभिर्वेष्टिते देवि वामादिभिः। शक्तिभिः सेविते धात्रिलक्ष्म्यादिशक्त्यष्टकैः संयुते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्चिते पञ्चबाणात्मिके पञ्चबाणेन रत्या च सम्भाविते प्रीतिभाजा वसन्ते सदानन्दिते भक्तिभाजां परं श्रेयसे कल्पसे योगिनां मानसे द्योतसे छन्दसामोजसां राजसे गीतविद्या विनोदातितृष्णेन कृष्णेन सम्पूज्यसे भक्तिमच्चेतसा वेदसा स्तूयसे विश्वहृद्येन वाद्येन विद्याधरैर्गीयसे। श्रवणहरण दक्षिणक्वाणया वीणया किन्नरैर्गीयसे यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्चसे सर्वसौभाग्यवाञ्छावतीभिर्वधूभिः सुराणां समाराध्यसे सर्वविद्याविशेषात्मकं चाटुगाथा समुच्चारणं कण्ठमालोलसत् वर्णराजित्रयं कोमलश्यामलोद्धारपक्षद्वयं तुण्डशोभातिदूरीभवत् किं शुकं तं शुकं लालयन्ती परिक्रीडसे। पाणिपद्मद्वयेनाक्षमालामपि स्फाटिकीं ज्ञानसारात्मकं पुस्तकं चापरेणाङ्कुशं पाशमाबिभ्रति येन सञ्चिन्त्यसे चेतसा तस्य वक्त्रान्तरा गद्यपद्यात्मिका भारती निःसरेत्। येन वा यावका भाकृतिर्भाव्यसे तस्य वश्या भवन्ति स्त्रियः पुरुषा येन वा शातकुम्भद्युतिर्भाव्यसे सोऽपि लक्ष्मीसहस्रैः परिक्रीडते। किं न सिद्ध्येद्वपुष्यामलं कोमलं चन्द्रचूडान्वितं तावकं ध्यायतः। तस्य लीला सरोवारिधिस्तस्य केलीवनं नन्दनं तस्य भद्रासनं भूतलम् तस्य गीर्देवता किङ्करी तस्य चाज्ञाकरी श्री स्वयम्। सर्वात्मिके सर्वमन्त्रात्मिके सर्वतन्त्रात्मिके सर्वयन्त्रात्मिके सर्वपीठात्मिके सर्वतत्त्वात्मिके सर्वशक्त्यात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्वनादात्मिके सर्वशब्दात्मिके सर्वविश्वात्मिके सर्वदीक्षात्मिके सर्वचक्रात्मिके सर्वमुद्रात्मिके सर्वतीर्थात्मिके सर्ववर्णात्मिके सर्वगे हे जगन्मातृके पाहि मां पाहि मां पाहि। तुभ्यं नमो देवि तुभ्यं नमो देवि तुभ्यं नमः।